जिस वक्त सारा विश्व गहरी नींद में सो रहा होता है, तब भी यह ब्रह्मांड जागता ही रहता है। अनंत अंतरिक्ष में नवग्रह लगातार अपना गोचर कर रहे होते हैं और उसी रात के सन्नाटे में आपके अगले दिन का भाग्य लिखा जा रहा होता है। सुबह आँख खुलने पर जो अचानक सुख या दुख मिलते हैं, जो घटनाएं घटती हैं, वो इन्हीं ग्रहों की खामोश चाल का नतीजा है। जरा सोचिए, अगर नींद के दौरान ही हम एक ऐसी ब्रह्मांडीय ध्वनि से जुड़ जाएं जो इन ग्रहों के क्रूर गोचर को शांत कर दे, आपके भाग्य की दिशा ही बदल दे। राधे राधे, जय श्री कृष्ण। स्वागत है आप सभी का एक बार फिर से आपके अपने चैनल कर्म वेदिका पर, जहां आज हम उसी रहस्य को उजागर कर रहे हैं। हमारे अंतरिक्ष में कुल 27 नक्षत्र हैं और नवग्रह इन्हीं नक्षत्रों से होकर गुजरते हैं। इसीलिए आज हम ग्रह यामल तंत्र के इस सिद्ध श्री नवग्रह कवच का पूरे 27 बार श्रवण करेंगे। लेकिन किसी भी तांत्रिक पाठ को जागृत करने के लिए उसका विनियोग अनिवार्य है। तो आइए सबसे पहले जल हाथ में लेकर विनियोग करें, फिर अपनी आंखें बंद करें और अपने भाग्य को ग्रहों के इस अद्भुत ऊर्जा चक्र से जोड़ लें। अथ विनियोगः। ॐ अस्य श्री नवग्रह कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः नवग्रह देवता सर्वाबाधा प्रशमनार्थे जपे विनियोगः। अथ मूल कवच पाठ। शिरो में पातु मार्तण्डव कपालं रोहिणीपति मुखं मंगारकः पातु कण्ठं चा शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं चा शनिः पातु जिह्वां मे दितिनन्दनः पादव केतुः सदा पातु वारः सर्वाङ्गमेव च तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशवराशिः सदा पातु योगाश्च स्थिरमेव च गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी सा चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो में पातु मार्तण्डव कपालं रोहिणीपति मुखं मंगारकः पातु कण्ठं चा शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं चा शनिः पातु जिह्वां मे दितिनन्दनः पादव केतुः सदा पातु वारः सर्वाङ्गमेव च तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशवराशिः सदा पातु योगाश्च स्थिरमेव च गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेदस्तु। भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादव केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादव केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादव केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री। रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। शिरो मे पातु मार्तण्डव कपालं रोहिणीपति। मुखं मङ्गारकः पातु कण्ठं च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादवकेतुः सदा पातु वारः सर्वाङ्गमेव च। तिथि अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशवराशिः सदा पातु योगाश्च स्थिरमेव च। गृहं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतां रक्षां पठेदस्तु भक्तया सा प्रयतः सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनुमाप्नुयात्। अर्थात भगवान सूर्य मेरे सिर की, चंद्रमा माथे की, मंगल मुख की और बुध मेरे कंठ की रक्षा करें। देवगुरु बृहस्पति मेरे बुद्धि की, शुक्र हृदय की, शनि पेट की और राहु मेरे जीभ की रक्षा करें। केतु मेरे पैरों की और सातों वार मेरे संपूर्ण अंगों की रक्षा करें। तिथियां, आठों दिशाएं और नक्षत्र सदा मेरे शरीर की रक्षा करें। राशियां मेरे कंधों की रक्षा करें और योग मुझ में स्थिरता बनाए रखें। सभी शुभ फलदायी नवग्रह मेरे गुप्त अंगों की रक्षा करें। जो भी बुद्धिमान मनुष्य पवित्र होकर और पूरी भक्ति भाव से इस रक्षा कवच का पाठ करता है, उसे अणिमा आदि सभी सिद्धियां निश्चित रूप से प्राप्त होती हैं। इस कवच के प्रभाव से वह दीर्घायु, सुखी और जीवन के हर संघर्ष में विजयी होता है। अपुत्र को संतान और धन की इच्छा रखने वाले को धन की प्राप्ति होती है। नवग्रहों का यह तांत्रिक कवच अपना चमत्कारिक फल अवश्य देता है। ये शास्त्रों का अटल सत्य है। लेकिन आपकी व्यक्तिगत जन्म कुंडली में कौन सा ग्रह किस भाव में बैठकर आपकी राह रोक रहा है? चाहे आप राजनीति के क्षेत्र में अपना परचम लहराना चाहते हो, विदेश से जुड़े किसी धन या निवेश की बाधा में फंसे हों, या फिर अपने विवाह के लिए परिवार की सहमति पानी हो, हर उलझन का सटीक जवाब आपकी जन्म कुंडली के ग्रहों में दर्ज है। अपनी कुंडली का गहराई से विश्लेषण करवाने और सबसे सटीक ज्योतिषीय उपाय जानने के लिए कर्म वेदिका से अवश्य जुड़ें। स्क्रीन पर दिए गए हमारे नंबर पर व्हाट्सएप ज़रूर करें। ध्यान रखिए, WhatsApp number blue tick verified होना ही चाहिए। वीडियो को लाइक करें और इस ब्रह्मांडीय ऊर्जा को अपनों के साथ साझा अवश्य करें। नवग्रह आप सभी का मार्ग प्रशस्त करें। मिलते हैं अगले वीडियो में, तब तक के लिए अपना और अपनों का ख्याल रखिए। राधे राधे, जय श्री कृष्ण।